घृतवती भुवनानामभिशरेयो अनभ्ये पृथिवी मधुदुघे सुपेशसा द्यावा पृथिवी अवरुणस्य धर्मणा विखकभीति अचारे भूरिरेतसा चतुष्कोणमण्डलं कृत्वा ततुपरि नैवेद्यपात्रान्निधायो गायत्रीमन्त्रेण पात्रान् सम्प्रोक्षो धेनवाः अमृते कृत्य सत्यन्त्वरतेन परिषिञ्चामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वकं नमस्कारं करोमि। तथा च मङ्गलारारतिक्ष दीपं दर्शयामि।